दृष्टे पाठ्यन्ते तेषां नाम एतेषां सूत्राणां चर्चा नाम चतुर्दशसूत्राणि यानि उक्तानि एतेषां सूत्राणाम् अन्त्याः अन्तिमवर्णाः ये सन्ति तद् यः उक्तम् आसीत् ये वर्णाः सन्ति ते इतः भवन्ति इति तौ इतः इतः भवन्ति नाम सम्यगाः नाम एतेषां चतुर्दशानां वर्णानाम् इति संज्ञा इति संज्ञा संज्ञा इत्युक्ते मया उक्तं कार्यसंज्ञा इदानीम् उदाहरणार्थम् अस्माकं संज्ञा अस्ति एकैकस्य एकैका संज्ञा अस्ति नाम तत्र सम्बोधनार्थं तत्र भवति एका संज्ञा वैयक्तिकरूपेण भवति नाम व्यक्तिगतरूपेण नाम एकैकस्य एकैकं नाम अथवा एकैका संज्ञा किन्तु समुदायरूपेणापि एका संज्ञा भवति कथं पुरुषाः इति उच्यन्ते एतेषां सर्वेषाम् एका संज्ञा भवति समुदायरूपेण नाम सामुदायिकरूपेण समुदायरूपेण एका संज्ञा भवति अनन्तरं स्त्रियः अथवा महिलाः इति तथा अनन्तरं भवतां सर्वेषामपि एकं नाम कथं छात्राः इति अङ्गीकर्तुं शक्नुवन्ति न वयम् अध्यापकः व्याकरणशास्त्रे छात्राः तथा स्वीकुर्मः तर्हि तादृश छात्राः इति भवतां सर्वेषाम् एकं समुदायरूपणीयं नाम एवमेव अत्र संज्ञा अत्र एतेषां नाम अन्ते विद्यमानानां सर्वेषामपि इति संज्ञा इति संज्ञा यस्य अस्ति तस्य लोपः इति उत्तरत्र उच्यते लोपः एतस्य लोपः अतः एषाम् अन्त्याः इतः अकारादिषु अकारः उच्चारणार्थः हकारादिषु हकारादिषु इत्युक्ते हय वर ला ञ म ण न छ ख ख ष इत्यादि एतादृशम् एतेषां प्रकृते पुरतः यः अकारः वस्तुतः अत्र संस्कृतेव भवति वर्णद्वयम् अस्ति अक्षरद्वयम् अस्ति ह इत्यत्र एषः अकारः एषः अकारः संसज्ञकः न एषां प्रत्याः इतः एषां प्रत्याः इतः इत्युक्तं तेषां सूत्राणां यः नकारः अस्ति अथवा ते वर्णाः सन्ति ते सर्वेपि सम्यकाः इत्युक्तं किन्तु अत्र यः अकारः उक्तः सः सम्यकः न किन्तु उच्चारणसौकर्यार्थं सः अकारः अस्ति नाम हूयुरु इति वक्तुं क्लेशाय वक्तुं शक्नुवन्ति वा क्लेशाय हयवर इति वक्तुं कष्टम् अनुभवन्ति हयवर इति वक्तुं शक्नुवन्ति क्लेशाय उच्चारणसौकर्यार्थम् अत्र अकारः तस्य गणना नास्ति तत्र ह इत्युक्ते हकारः इत्युक्ते ह इति हु हु इत्यर्थः ह इत्युक्ते हु अतः हकारादिषु आय
आदर्श समझाव का कामना किंतु दंड तस्य अपवाद अपवाद अत्र नास्ति अपवाद निवार लंड मध्ये तो लंड सूत्रमस्ति Yeah.
इत्यनेन मेघस्य लकारस्य ग्रहणं मेघस्य लकारस्य र इति रलयोः संज्ञा इत्युच्यते अत्र सिद्धान्तं र इति रलयोः संज्ञा रेफः लकारः इति अनयोः संज्ञा तदर्थं तत्र इत्संज्ञकः स्पष्टमग्रे प्रवेश अत्र अन्यथा कुतूहलमासीत् किमर्थमत्र ई संज्ञा ते पृच्छेयुः किन्तु सः तदा प्रश्नः सुग्रीवाक्यं प्रश्नः अतः पृच्छन् चेत् पाठितेषु पाठ्यते प्रश्नाः मध्ये अन्याः प्रश्नाः अतः पाठकार्थमा स्पष्टमग्रे भविष्यति नाम गुरुं प्रति यदि प्रश्नः क्रियते तदग्रे आगच्छति अनन्तरं वदामि मया तत्र अनन्तरं शेषं कोऽपि न भविष्यति श्रोतुमत्र आगतो वा अथवा प्रश्ने गतो कोऽपि न भवति रक्षिता भवति कः गुरुः रक्षितः इदानीं लण्ठेतु इति सम्यक् लण्ठेति लट् लण्ठि नाम यः अकारः अस्ति सः सम्यक् इति नाम उच्चारणार्थं न सः अकारः उच्चारणार्थं न किन्तु सम्यक् अनन्तरं हलान्ते इति सूत्रं नाम अष्टाध्यायीसूत्राणि सन्ति तत्र सूत्रम् अयमित्यादि माहेश्वरं सूत्रं पाणिनिसूत्राणि एतत्तु अलङ्क्यम् अत्र एव विभागः भवति अन्त्यम् इति छेद फलन्त्यं नाम फलन्त्यम् इति सूत्रं द्वारमुक्तं तत्र तत्र सिद्धान्तं द्वारमुक्तं कुतः इति फल् इत्यस्य अर्थः कः इति न ज्ञातम् एतावत्पर्यन्तं फल् इति संज्ञा किन्तु तस्याः कः अर्थः इति न ज्ञायते इति कारणात् फल् अन्त्यम् इति फल् इति सूत्रे अन्त्यम् इति स्यात् हल् इति सूत्रे अन्त्यम् इत्स्यात् अनन्तरम् आदिनत्येन सहित इत्यनेन अत्र नकारेण सहितः यः हकारः सः मध्यगानावर्णानां संज्ञापूर्तिः इति कृत्वा पुनः हलन्त्यम् इति सूत्रम् उक्त्वा हलन्त्यम् इति हल् नाम तत् तत्र किन्तु अत्र हल् इत्युक्ते हल् इत्युक्ते हकारवर्णाः हल् हल् अत्र हाय हल् अत्र अस्ति किल हल् नाम हाय हरण इत्यादि नाम व्यञ्जनाक्षराणि वर्गीयव्यञ्जनानि अनन्तरम् अवर्ग्यानि तत्र सन्ति किल तेषां वर्णानां ग्रहणं भवति हल् इति तर्हि अन्त्यं तस्य अन्वयः अन्त्यं हल् अन्त्यं हल् उपदेशे अजनं न तद् उत्तरत्रवचते पूर्वं पूर्वेष्व दृष्टं पदं सूत्रान्तराद अनुवर्तनीयम् इति अग्रे वाक्यमस्ति उपदेशे अजनुनास्ति इति सूत्रमस्ति तत्र इति अनुवृत्ति अनुवृत्त्यां तस्मात् सूत्रात् आकर्षणम् अथवा आनयनम् इति आनयनं तेन किम् अन्त्यं फल् इति स्यात् अन्त्यं फल् तदेव उक्तं स्वदेशे तत्र
किमस्ति तत्र उपदेशे तृणाशक इति अस्ति किल, तत्र उपदेशे तस्यापि अनुवृत्तिः तेन उपदेशे अन्त्यं सूत्रस्य एतस्य सूत्रस्य एषा वृत्तिः इति वदन्ति वृत्तिः इति नाम वृत्तिः तत् विवरणं यत् सूत्रस्य विवरणं सूत्रे किं भवति यतः उपाख्यानं सन्दिग्धम् इति अस्ति किल तादृश यत् वक्तव्यं तत्सूक्ष्मरूपेण किन्तु तत्र आवश्यकानि यानि पदानि भवन्ति पूर्वसूत्रात् आनीयानि तेषाम् आनयन्ति तत्र उच्यते तर्हि इदानीं किं जातम् अन्त्यं फल् इति स्यात् तदेव उपदेशे अन्त्यं फल् इति स्यात् तत्र उपदेशे इति अस्ति उपदेशः इति कः उपदेशः इति उच्यते उच्यते उपदेश आशोचार्थम् उपदेशः इत्युक्ते गुरुपदेशः इत्यादि क्रियते उपदेशः इति वचनम् इति अर्थः वचनं वचनम् इत्युक्ते उच्चारणम् अस्माभिः अक्षराणि उच्चारयन्ति तदेव वचनम् इत्यर्थः अस्माकं नाम मनुष्याणां वाक् वाक्शक्तिः एका प्रधानतः इतरप्राणिभ्यः मनुष्यः अपि प्राणी भवति तस्य प्राणाः सन्ति सः प्राणी अस्माकं प्राणाः सन्ति अतः पञ्चप्राण इति वदन्ति तस्य मैसूर्पाक् इत्युक्ते पञ्चप्राण अतः अस्माकं प्राणाः पञ्च अतः प्राणाभवमानश्चानश्चप्राणाः सन्ति आहुतिं स्वीकरोति तदानीं ते अत्र प्राणाय स्वाहा अस्तु इदानीं एतेषाम् उपदेशः इति उच्चारणम् इति प्राणिनां वैशिष्ट्यं किम् इति नाम मनुष्यस्य प्राणिषु मनुष्यस्य वैशिष्ट्यं किम् इति वाक्शक्तिः एकाधिका बुद्धिः इतरेषां प्राणिनाम् अस्ति अस्ति अस्त्येव किन्तु अभिव्यक्तिं कर्तुं न शक्नुवन्ति अथवा तस्य अङ्गाङ्गानि अनुकूलानि मनुष्यस्य यथा यथा अङ्गानि सन्ति अतः अभिव्यक्तिः क्लेशाय किन्तु एतस्य मनुष्यस्य वाक्स्थितिः प्रधानमानम् इदानीम् उपदेशः इति आद्योच्चारणम् आद्यम् यद् उच्चारणं नाम प्रथमतः इदं प्रथमतया इति वदन्ति इदं प्रथमतया उच्चारणं यदस्ति तत् उपदेशः इदं प्रथमतया उच्चारणम् इत्युक्ते यथा एतस्य यदा अयोनि इत्यादि ज्ञातं अयोनि इत्यादि इदं प्रथमतया उच्चारणं वदतः सूत्रम् इत्युक्ते व्यवहारे पूर्वं नासीत् इदं प्रथमतया तस्य उच्चार्य उपदेशः एवं गुरुणा उपदेशः दीयते इत्यत्रापि सः उच्चारः इति तेषाम् उच्चारः तर्हि उक्तम् इति प्रथमतः नाम वेदस्य प्रथमतः उच्चारः भवति उपनयनानन्तरम् अतः गुरुपदेशः इति यथा पठे किन्तु अत्र उपदेशः यद्यपि ऋष्यादीनां मुनिप्रकृतीनां यद् आदिमम् उच्चारणमस्ति तदत्र आद्यमुच्चारणमस्ति तद् उपदेशः इति किन्तु अत्र परिगणनार्थं उपदेशाः के के भवन्ति इति अत्र मूलेन व्याख्यानम् धातुसूत्रगुणगणोणादि अनन्तरं वाच्यलिङ्गानुशासनं आगमप्रत्यादेशाः उपदेशाः प्रकीर्तिकाः धातवः भवति इत्यत्र भूधातुः
गच्छन्ति इत्यत्र गम् तथा वर्तते किल एतेषां धातूनाम् उपदेशत्वम् अस्ति नाम अयम् उपदेशत्वेन अनन्तरं सूत्रं नाम चतुर्दशसूत्राणि अथवा अलङ्कारं अलङ्कृतम् इति एतत् सूत्रं तदपि तत्र गणः गणः इति दशगणः प्रत्ययः अनन्तरं गुणादि गुणादिप्रत्ययः इति भवति गुणादिप्रकरणम् इति एकमस्ति तद् नाम धातूनां तत्र वाच्यलिङ्गांशः अहं वाच्यः नाम अर्थः अर्थः कः भवति एकस्य शब्दस्य अर्थः कः अनन्तरं लिङ्गं किं भवति इति वाच्यलिङ्गांशः तस्य अनुशासनं नाम वचामि सः अमरकोशः अमरकोशादि नामलिङ्गानुशासनम् इति अस्य नामैः शब्दः नामरूपयो नामरूपयो इति नामैः शब्दः तस्य यदा शब्दः श्रूयते तदानीं तस्य रूपस्य उपस्थितिः भवति अस्माकम् इदानीं कोऽपि शब्दः तस्य एवं प्रभावः अस्ति नाम सर्वं शब्देन भासते तस्य हरिकारिकः तथा नाम सर्वेषां शब्दानां सर्वेषाम् अर्थानाम् अर्थानाम् इत्युक्ते वस्तूनां पदार्थाः इत्युक्ते एते पदार्थाः इति पदार्थाः इत्युक्ते पदस्य अर्थाः नाम पदेन सूच्याः अर्थाः अथवा पदेन वाच्याः अर्थाः पदार्थाः एतेषां सर्वेषां पदार्थानां तत्र मनुष्यापि एकः पदार्थः किमर्थं पदस्य अर्थः पदार्थः नाम मनुष्यः इति पदस्य अयम् अर्थः भवति तर्हि पदार्थयोः नाम शब्दार्थयोः अविनाभावसम्बन्धः यथा वागर्थालसम्बन्धो इति अस्ति किल वागर्थालसम्बन्धो इति अत्र पाठनीयमिति उक्तमासीत् अतः अत्रैव इदानीमेव वागर्थाः सम्पृक्तौ इति वाक् अर्थौ यथा सम्पृक्तौ सहभावः साहित्यं साहित्यं यथा उमामहेश्वरोऽपि तथैव सः उमामहेश्वरो तादृश अर्थनारीश्वरः पर्वतीपरमेश्वरो तथा तथैव शब्दार्थयोः अपि सम्बन्धः नाम यः कोऽपि शब्दः उच्यते तेन अर्थस्य बोधः नाम इदानीं आसन्दः स्यूतः इत्यादि यद्यपि भवतां सकाशे नास्ति इति कुर्वन्ति अथवा इदानीं स्यूतः हस्तेन किन्तु शब्दस्य वचनेन तादृशम् एकं वस्तु तत्र उपस्थितं भवति नाम अस्माकं मनसि उपस्थितिः तस्य जाये तादृश अयम् अर्थः शब्दस्य तादृशप्रभावः अस्ति अनन्तरं यद्यपि वस्तु भवतु तस्य वाचकः तस्य बोधकः एकः शब्दः अस्ति अतः शब्दः एव अर्थम् अत्र आविष्करोति शब्दः एव तत्र स्फोटवादः एकः शब्दः एव तद् वस्तुरूपं पठति इत्या मनसि उपस्थापयति तथा वदति इदानीम् अहम् अमेरिका इति वदति भवद्भिः यत्र अमेरिकानगरं न द्रष्टुं दृष्टं स्यात् तथापि मनसि उपस्थितिः भवति किल मनसि एका कल्पना अत्र भवति किमर्थम् अमेरिका इति शब्दस्य तादृशप्रभावः अमेरिका इति अथवा देहली देहलीनगरम् अथवा गङ्गा यमुना अतः एव यमुना इति स्नानसमये तथा वदन्ति जलेऽस्मिन् सन्धिं कुरु नाम अस्माकं स्नानं यदा भवति यत्किमपि जलं भवतु तत्र गङ्गेजयनेन उक्त्वा नाम एषा गङ्गा अस्ति इत्यत् किन्तु गङ्गा कथम् अत्र आगच्छति गङ्गा इति शब्दस्य वचनेन तादृश उपस्थितिः गङ्गा कुत्र अस्ति अथवा
कीदृशी अस्ति अत्र कावेरी कावेरी प्रतिदिनं तत्र विभक्ति एवं तस्य शब्दस्य एतादृश उपस्थितिः अथवा उपस्थापकत्वं तथा अथवा स्मारकत्वं अथवा वाचकत्वं बोधकत्वं तत्र वर्तते एवम् एतादृशशब्दस्य अत्र एवं वाच्यलिङ्गानुसारं यत्र वाच्यः नाम तत् वाच्यः अर्थः तत् शब्देन उच्यते शब्दः न भवति नाम शब्दस्य उच्चारणेन ज्ञायते इति कारणात् सः वाच्यः वस्तुतः शब्देन उपस्थाप्यते तादृशः वाच्यलिङ्गानुसारं नामलिङ्गानुसारं आगमप्रत्यहादेशः आगमः इति आगमिति वेदः अपि आगमः इति भवति दुष्टशब्दः आगमः अनन्तरम् आगमशास्त्रम् इति किन्तु अत्र आगमः इति आगमः आदेशः इति व्याकरणं तत् भवति न जानाति इति मन्ये अत्र न जानाति चेत् अग्रे भवति आगमः आदेशः प्रत्ययः इत्यादयः अत्रैव एते सर्वे उपदेशशब्देन गृह्यन्ते तर्हि इदानीम् फलन्त्यम् इति उपदेशे अन्त्यं फलम् उपदेशे इत्युक्ते इदानीं सूत्रम् अत्र उपदेशः अतः अत्र यत् अन्त्यं फल् अस्ति इत्यादयः सन्ति तेषां संज्ञा फलन्त्यम् इत्यस्य काशः तर्हि उपदेश आगमः पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्रात् तथैव अलन्त्यसूत्रमस्ति तथा अन्वयः कृतः अन्त्यं फल इति अलन्त्यमिति सूत्रे उपदेशे अजनुनास्ति तस्य सङ्ख्या अनन्तरम्